सद्वृत्तैः समलंकृता रसवती आकाशवाणी प्रिया कम नो कर्षति माननीयमनुजम् गीर्वाणवाणी प्रियम्। वार्तां सन्तनुते रवौ बहुविधां साप्ताहिकीं याधुना सेवन्तां कवयो बुधाः सहृदयास्तां प्रार्थये साधना। स्वागतम् अत्र भवतां संस्कृतानुरागिणां श्रोतॄणाम् आकाशवाण्याः संस्कृत साप्ताहिकी कार्यक्रमेऽस्मिन्। संस्कृत साप्ताहिक कार्यक्रमस्य नूतनम् अङ्कम् आदाय अद्य भवतीनां च मनोरञ्जनार्था उपस्थिता इयं कार्यक्रम प्रस्तोत्री साधना शर्मा। प्रियाः श्रोतारः, सुन्दरेण कार्यक्रमस्य प्रारम्भं कुर्मः। सुभाषितं गायति मम सहयोगी पुनीत त्रिपाठी। शृणुमः तावत्। सुलभाः पुरुषा राजन् सततं प्रियवादिनः अप्रियस्य तु पथ्यस्य वक्ता श्रोता च दुर्लभः। अर्थात, हे राजन, हमेशा मधुर भाषा बोलने वाले लोग आसानी से उपलब्ध हो जाते हैं, परंतु जो लोग सच बोलते हैं, भले ही वह अप्रिय हों, ऐसे लोग दुर्लभ होते हैं। सत्यं जीवनस्य रहस्यम् उद्घाटयति इदं सुभाषितम्। जीवनम् आनन्दं प्रयच्छति भक्तिः। प्रियाणि मित्राणि, प्रसंगांशे शृणुमः सहयोगिनं नरेन्द्र दत्त सेमवालम्। चन्दन चर्चित नील कलेवर पीत वसन वनमाले केली चलन मणिकुण्डल मण्डित गण्डयुग स्मितशाले हरिरिह मुग्ध वधू निकरे विलासिनी विलसति केली परे। अहो, मधुर भक्ति रसरताः सम्प्रति वयम्। अस्माकं प्रियाः प्रबुद्धाः श्रोतारः इदानीम् अखिल विश्वस्मिन् सञ्जातानि सकलानि कार्याणि ज्ञातुं साप्ताहिक वार्ताः आदाय समुपस्थिता अस्ति अस्माकं सहयोगिनी डॉक्टर सुषमा कुमारी। वित्तमन्त्रिणा निर्मला सीतारमण महाभागया लोकसभायां वित्तीय प्रवर्तमान आगामि वर्षाय च कृते अन्तरिम आय व्यय पत्रकं सम्प्रस्तुतम्। अन्तरिम आय व्यय विवरणे आयात शुल्कं समेत्य प्रत्यक्ष अप्रत्यक्ष करदरेषु किमपि परिवर्तनं नैव विहितम्। मन्त्रिमण्डलेन सार्वजनिक वितरण प्रणाली अन्तर्गतम् अन्त्योदय अन्न योजनायाः परिवाराणां कृते शर्करा शैथिल्यम् अभिसंस्तुतम्। झारखण्ड मुक्ति मोर्चा दलस्य नेता चम्पैशोरेन राज्यपालं मेलनं विधाय झारखण्ड प्रदेशे नूतन प्रशासन विरचन विश्वासः प्रकटितः। अधिगतम् अस्माभिः साप्ताहिक वैश्विक वृत्तान्तम्। सम्प्रति क्रमः अस्ति विश्वभाषायाः संस्कृत भाषायाः विदुषां साक्षात्कारस्य ज्ञान विज्ञान प्रभागः। अद्य अस्माभिः सह अस्मिन् प्रभागे संवादाय समुपस्थिताः सन्ति उत्तराखण्ड संस्कृत विश्वविद्यालयस्य पूर्वकुलपतिः वास्तुशास्त्र विभागस्य श्रीलाल बहादुर शास्त्री, राष्ट्रिय संस्कृत विश्वविद्यालये विभागाध्यक्षाः प्रोफेसर देवी प्रसाद त्रिपाठी महोदयाः। साक्षात्कारं साधयति अस्माकं सहयोगिनी निधि तिवारी।
प्रियाः श्रोतारः भवतां समेषां ज्ञानाभिवर्धनाय अद्य अत्र आकाशवाण्याम् अस्माभिः सह एतस्य कार्यक्रमस्य ज्ञानविज्ञान प्रभागे उपस्थिताः सन्ति श्री लालबहादुर शास्त्री राष्ट्रिय संस्कृत विश्वविद्यालयस्य वास्तुशास्त्र विभागाध्यक्षाः उत्तराखण्ड संस्कृत विश्वविद्यालयस्य कुलपतिचराः प्रोफेसर देवी प्रसाद त्रिपाठी महाभागाः। नमस्करोमि महोदय। नमो नमः। महोदय, प्रथमा जिज्ञासा इयं वर्तते यत् जनसम्मर्दे अस्मिन् आधुनिकसमाजे वास्तुशास्त्रस्य उपयोगिता कथमस्ति, यतोहि भौगोलिकसंरचनाः अपि न्यूनाः जाताः। प्रयासं कृत्वापि जनाः वास्तुपरायणाः भवितुं नैव शक्नुवन्ति। बहु समीचीनः प्रश्नः। सम्प्रति वास्तुशास्त्रस्य प्रसारः समाजे दृश्यते, परन्तु सम्यक्तया वास्तुशास्त्रस्य विन्यासः कुत्र कथं स्यात् इति न दृश्यते। तत्र कारणमस्ति वास्तुशास्त्रस्य या शास्त्रीयः परम्परा अस्ति तस्मिन् सन्दर्भे बहवः जना न जानन्ति। केवलं ते आपणे ये साम्प्रतिकः वास्तुशास्त्रिणः सन्ति ते यत् कथयन्ति तम् अनुसृत्य एव जनाः स्वीकुर्वन्ति। परन्तु कारणं किमस्ति, अस्माकं वास्तुशास्त्रसन्दर्भे प्रथमः वास्तुशास्त्रं किमस्ति, यस्मिन् वसति जनः वा प्राणिनः यत्र वसन्ति तदेव वास्तुः। अर्थात् यत्र कुत्रापि केऽपि प्राणिनः निवसन्ति ते निवसन्ति तदेव वास्तुः, अर्थात् तेषां तदेव वास्तु भवति। यत्र जनाः निवसन्ति जनाः यत्र निवसन्ति तदेव तेषां वास्तुशास्त्रम् अस्ति। यथा प्रथम अस्ति कि यथा जनाः कुत्र कुत्र निवसन्ति, जनाः कीदृशः जनाः, यथा छात्राः निवसन्ति तो छात्राणां कृतेपि वास्तुशास्त्रस्य प्रयासः तु करणीयः, परन्तु तत्र अपि अधिकं महत्वं न भवति। यथा छात्राः छात्रावासे निवसन्ति वा आश्रमे निवसन्ति या गुरुकुले निवसन्ति, तत्र गुरुकुलीय वास्तुशास्त्रं भिन्नं भवति, विद्यालये वास्तुशास्त्रं भिन्नं भवति, वा यत्र ब्रह्मचारिणः निवसन्ति तेषां वास्तुशास्त्रम् अपि भिन्नं भवति। परन्तु गृहाणां यत्र गृहस्थिनः भवन्ति तो गृहस्थाः ये भवन्ति तेषां वास्तुशास्त्रम् अत्यधिकं तत्र प्रभावः वास्तुशास्त्रस्य भवति। कारणं किमस्ति, गृहिणी गृहमुच्यते। यत्र गृहिणी भवति तदेव गृहं भवति। गृहं नाम केवलं ये गृहस्थः सन्ति तेषां गृहस्य नाम एव केवलं गृहम्। ये ब्रह्मचारिणः भवन्ति तेषां गृहस्य नाम गृहं न भवति, ये सन्यासिनः भवन्ति तेषां गृहस्य नाम अपि गृहं न भवति। तो गृहं कस्य नाम भवति, केवलं ये गृहस्थाः भवन्ति तेषाम् एव गृह। परन्तु गृहस्थेषु अपि गृहिणी गृहमुच्यते तदेव। परन्तु तत्र वास्तुशास्त्रस्य कथं विन्यासः स्यात्, प्रथमदृष्ट्या सम्प्रति जनाः किं कुर्वन्ति, यत्र कुत्रापि दृश्यते ये समाजे आधुनिक वास्तुशास्त्रिणः भवन्ति ते किं कुर्वन्ति, ते केवलं दिक् इति दृष्ट्वा इदं करणीयम् इदं न करणीयम् इदं करणीयम् इदं न करणीयम् इति कुर्वन्ति। परन्तु तत्र वास्तविकरूपेण वास्तुशास्त्रस्य कृतेः प्रथमदृष्ट्या वास्तुशास्त्रं किमस्ति, साम्प्रतिकं वातावरणीय शास्त्रम्। कस्मिन् वातावरणे कः निवसेत्, तत्र निवसा यदि सः अस्मिन् वातावरणे कोऽपि निवसति सः सम्यक् भविष्यति वा सुखिनः भविष्यति इत्यस्मिन् सन्दर्भे वातावरणस्य प्रभावः मनसि उपरि भवति, स्वास्थ्यस्य उपरि भवति। तो मानसिक स्वास्थ्योपरि भवति, भौतिक स्वास्थ्योपरि अपि अधिकतरं वातावरणस्य प्रभावः भवति। अधिकरूपेण वातावरणस्य प्रभावः मानसिकरूपे भवति। तो मानसिक रूपे यदि विचलनं यदि भवति तर्हि सर्वाधिकं आधि भवति। आधि भवति मानसिकः, व्याधि भवति शारीरिकः। एवं स्वस्थ मस्तिष्के स्वस्थं शरीरं। तो स्वस्थ मस्तिष्के एव स्वस्थ शरीरे, स्वस्थ शरीरे एव स्वस्थ मस्तिष्कः भवति। अर्थात् कारणं किं तत्र भवति, प्रथमदृष्ट्या
भौतिकम आवश्यकम भवति, भौतिके एव अभौतिकम निवसति। तो मानवः कीदृशः भवति? मानवः भवति भौतिकः अभौतिकोऽपि वा। तो अभौतिकः मानवः जीवात्मा, जीवः कः? अभौतिकः, भौतिकः कः? भौतिकम शरीरम। तो जीवस्य कृते शरीरस्य आवश्यकता भवति, बिना शरीरेण जीव किमपि न कर्तुं शक्यते। शरीरस्य तो जीवस्य कृते शरीरस्य आवश्यकता, शरीरस्य कृते आवासस्य आवश्यकता। तो तर्हि तत्र त्रयाणां सम्बन्धः भवति, जीवः, शरीरम्, आवासः। तो अनयोः मध्ये सम्बन्धः कथं करणीयः तदेव वास्तुशास्त्रस्य प्राधान्यं भवति। परन्तु साम्प्रतिकाः ये जनाः वास्तुशास्त्रं स्वीकुर्वन्ति ते केवलं दिक् इति दृष्ट्वा निर्णयं कुर्वन्ति, तथैव सम्यक् न भवति। दशकोणानि एवं विचिन्त्य एवं कुर्वन्ति। अस्तु आचार्य, यथा अस्माभिः श्रुतं यत् गृहस्थस्य क्रियाः सर्वाः न सिद्ध्यन्ति गृहं विना, एवं इति तावत् मनुष्यैः केन प्रकारेण स्वीय भवनानां गृहाणाम् अथवा निर्माणं करणीयं, यस्तु यदा भवान् उक्तवान् मानसिक शान्तये आत्मसुखाय च अनुकूलं भवेत्, कृपया प्रतिपादयन्तु। प्रायः किं भवति, गृहस्थस्य क्रिया सर्वा न सिद्ध्यन्ति गृहं विना। एवं प्रायः गृहस्थानाम् एव क्रिया भवति। प्रायः किं भवति, सर्वेषाम् आश्रमाणाम् आश्रमः अस्ति गृहस्थाश्रमः। गृहस्थाश्रमे सर्वेषाम् आश्रमाणाम् आश्रयः समीचीनम्। कोऽपि आश्रमः एतादृशः न भवति यत्र तेषां सर्वेषाम् आश्रय गृहस्थाश्रमः भवति। तो गृहस्थे एव तत्र कारणं भवति। कीदृशः? यदि धार्मिकः कार्यं भवति अस्मिन् गृहे भवेत्, या व्यक्तेः गृहं नास्ति, या सः कुत्रापि भाटके वा निवसति, तत्र गत्वा तत्र किमपि कार्यं करोति। कारणं किम् अस्ति? किमपि कार्यं, यथा मानवः किमपि करोति, शुभम् अशुभं वा, यदि शुभं कार्यं करोति तो शुभ कार्यस्य फलं कुत्र गच्छति? शरीरं भूमौ गच्छति। सदा सर्वदा किं भवति? शुभ कार्यम् अशुभ कार्यम् अनयोः द्वयोः फलं भूमौ प्रति गच्छति। अनेन संसाने गत्वा केऽपि जनाः तत्र शान्तिरूपेण न तिष्ठन्ति, विचलनं तत्र भवति। कारणं किं भवति? तत् अशुभक्रिया इति भवति। परन्तु देवालये सर्वे जनाः स्वस्तिनः भवन्ति, सुखिनः तत्र तिष्ठन्ति। कारणं किम् अस्ति? तत्र धनात्मकं वा तत्र शुभ कार्यं भवति, तत्र फलं शुभम्। अनेन कारणम् अनेन किं भवति? यत्र कुत्रापि अशुभ कार्यं यदि भवति चेत् तत्र शुभम् अग्रे स्यात्। किं कुर्वन्ति? तत्र यज्ञादिकं जनाः कुर्वन्ति, तदनन्तरम् एव तत्र शुभकार्यं भवितुं शक्यते, अन्यथा तत्र शुभकार्यं न भवितुं शक्यते। अनेन कारणेन यत्र कुत्रापि यदि गृहे शुभकार्याणि भवन्ति, गृहे यः जनः तत्र निवसति प्रतिदिनं तत्र सन्ध्यावन्दनादिकं कार्यं करोति, प्रतिदिनं तत्र दानं ददाति, प्रतिदिनं तत्र शुभकार्यं करोति, तस्य स्वभावोऽपि शुभः अस्ति, तस्य तपस्या अस्ति, तर्हि स्वाध्यायः तत्र करोति, तत्र निरन्तरं तत्र शुभकार्याणि भवन्ति। तेषां सर्वेषां कार्याणां फलं मनसि तु आगच्छत्येव, परन्तु भूमौ प्रति अपि गच्छन्ति। अनेन एव जनाः किं कथयन्ति? अस्य दोषः नास्ति। कस्य दोषः अस्ति? भूमेः दोषः अस्ति। यथा श्रवणकुमारं प्रति अपि गच्छति, जनाः कथयन्ति श्रवणकुमारेण स्वमातुः पित्रोः सेवा करोति, परन्तु अन्यदेशं प्रति यदि गच्छति तर्हि सः त्यक्त्वा अग्रे गच्छति। अग्रे गत्वा एकेन पृष्टं कथम् एतादृशं करोति कृतम्, त्वया एतादृशं कथं कृतं? तेन कथं कि मातुः कथयति तस्य दोषः नास्ति, भूमेः दोषः अस्ति। अनेन कारणेन एतेषां मनसि अस्य मनसि एतादृशः विचारः आगच्छन्ति। तर्हि एव तदेव किं भवति? तीर्थस्थानम् अपि तदेव भवन्ति।
यथा भूमौ आदिकाले यदा भूमेः निर्माणं यदा पूर्वकाले भवति स्म तर्हि तदा किमासीत् तदा किमपि कुत्रापि सर्वम् एतादृशमेव भवति यत्र जनाः निवसन्ति ऋषयः भवन्ति भूमिपूजनं भवति तर्हि शुभकार्येण शुभत्वेन भूमेः फलं शुभं भवति अशुभत्वेन भूमेः फलं अशुभं भवति। अस्तु गुरुवर्य, वयम् आशास्महे यत् भवतां विचारेभ्यः अस्माकं श्रोतारः निश्चप्रचं लाभान्विताः अभवन्। आकाशवाण्याः एतस्मै विशिष्टसंवादाय भवद्भ्यः धन्यवादाः। नमो नमः, प्रणमामि। नमो नमः, शुभं भूयात्। इदानीं प्रियाः जागरूकाः श्रोतारः संस्कृत जगतः विधीयमानाः नाना गतिविधयः उपस्थाप्यन्ते अस्माकं सहयोगिना पुरुषोत्तम शर्मणा। जवाहरलाल नेहरू विश्वविद्यालयस्य संस्कृत विभागेन वैज्ञानिक प्रौद्योगिकी शब्दावली आयोगेन च सम्भूय द्विदिवसीया विद्वद्गोष्ठी समायोजिता। अस्यां संगोष्ठ्यां संस्कृत भाषा अखिल भारतीय शब्दावली चेति विषयम् अधिकृत्य विचार विमर्शः अभवत्। केन्द्रीय संस्कृत विश्वविद्यालयस्य जयपुर परिसरे साहित्य विद्या शाखया हरिविजयं महाकाव्यम् आश्रित्य 7 दिवसीया राष्ट्रिया कार्यशाला समायोजिता। एषा कार्यशाला जनवरी 30 दिनाङ्के सम्पन्ना अभवत्। अस्यां कार्यशालायां देशस्य विभिन्न राज्येभ्यः विद्वांसः छात्राश्च प्रतिभागिताम् अकुर्वन्। संस्कृत जगतः विषये वार्ताः श्रुताः। सम्प्रति अस्ति बाल मनोवल्लरी प्रभागः, तत् अहं करोमि। भो, अस्माकं रसिकाः श्रोतारः बालाः राष्ट्रस्य वस्तुतः समुन्नायकाः सन्ति। बालाः कथं सन्ति? इदानीं ऋतोः परिवर्तनं भवति, अतः इदानीम् अहम् एकां कवितां श्रावयामि। कवितायाः शीर्षकः वर्तते कुत्र त्वं गच्छसि। कुत्र त्वं गच्छसि? उद्यानं गच्छामि। कुत्र त्वं गच्छसि? तत्र किं पश्यसि? पुष्पवाटिकां पश्यामि। दृष्ट्वा किं करोषि? भ्रमणं करोमि। तेन किं जायते? आरोग्यं वर्धते। इदानीं क्रमः अस्ति एकं भारतं श्रेष्ठं भारतम्। अस्मिन् प्रभागे संस्कृत, हिन्दी, भारतीय भाषायां च भाषात्रयीम् अवलम्ब्य 5 वाक्यानि ज्ञापयति अस्माकं सहयोगिनी मुदिता वेतालः। प्रथमं वाक्यमस्ति, अस्माकं संविधानेन अस्मभ्यं 6 मौलिकाधिकाराः प्रदत्ताः। पहला वाक्य है, हमारे संविधान ने हमें 6 मौलिक अधिकार दिए हैं। गुजराती में आपना बंधारणे आपने 6 मूलभूत अधिकारो आप्या छे। द्वितीयं वाक्यमस्ति, संविधानस्य 3 भागे 12तः 35 पर्यन्तानुच्छेदाः मौलिक अधिकार संबद्धाः सन्ति। दूसरा वाक्य है, संविधान के भाग 3 में 12 से 35 अनुच्छेद मौलिक अधिकारों से संबंधित है। गुजराती में બંધારણના ભાગ 3માં કલબારથી 35 મૂળભૂત અધિકારો સાથે વ્યવહાર કરે છે। તૃતીયં વાક્યમસ્તિ, મૌલિકાધિકારાः संयुक्त राज्य अमेरिकायाः संविधानात् स्वीकृताः। तीसरा वाक्य है, मौलिक अधिकारों को संयुक्त राज्य अमेरिका के संविधान से लिया गया है। गुजराती में संयुक्त राज्य ઓફ અમેરિકાના બંધારણમાંથી મૂળભૂત અધિકારો લેવામાં આવ્યા છે। ધન્યવાદાः। समागता अस्ति अवसानवेला। अयि सुहृद्वर्याः, प्रियाः श्रोतारः, भवन्तः कार्यक्रमस्य सम्बद्धान् अनुभवान् अस्मभ्यं ईमेल माध्यमेन प्रेषयितुम् अर्हन्ति। अस्माकं ईमेल संकेतः वर्तते sanskritasaptahiki@gmail.com। आगामिनि सप्ताहे अस्मिन् एव समये नूतनम् अङ्कम् आदाय पुनः उपस्थापयिष्यामः। तावत्पर्यन्तं सर्वेभ्यः सादरम्
अभिवादनम, शुभम मंगलम।